श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकीय रामायणं बालकांडं सप्तचत्वारिंशः सर्गः। सप्तधातु कृते गर्भे दितिः परम दुःखिता, सहस्राक्षं दुराधर्षं वाक्यं सानुनया ब्रवीत्। ममापराधात् गर्भोऽयं सप्तधा शकलीकृतः, नापराधो हि देवेश तवात्र बलसूदन। प्रियं त्वत्कृतमिच्छामि मम गर्भ विपर्यये, मरुतां सप्त सप्तानां स्थानपाला भवन्तु ते। वातस्कन्धा इमे सप्त चरन्तु दिवि पुत्रक, मारुता इति विख्याता दिव्यरूपा ममात्मजाः। ब्रह्मलोकं चरत्वेक इन्द्रलोकं तथा परः, दिव्यवायुरिति ख्यातः तृतीयोऽपि महायशाः। चत्वारस्तु सुरश्रेष्ठ दिशो वै तव शासनात्, सञ्चरिष्यन्ति भद्रं ते कालेन हि ममात्मजाः। त्वत्कृतेनैव नाम्ना वै मारुता इति विश्रुताः, तस्यास्तद्वचनं श्रुत्वा सहस्राक्षः पुरन्दरः। उवाच प्राञ्जलिर्वाक्यम् इतीदं बलसूदनः, सर्वमेतद् यथोक्तं ते भविष्यति न संशयः। विचरिष्यन्ति भद्रं ते देवरूपास्तवात्मजाः, एवं तौ निश्चयं कृत्वा माता पुत्रौ तपोवने। जगमतुस्त्रिदिवं राम कृतार्थाविति नः श्रुतम्, एष देशः स काकुत्स्थ महेन्द्राध्युषितः पुरा। दितिं यत्र तपः सिद्धाम् एवं परिचचार सः, इक्ष्वाकोस्तु नरव्याघ्र पुत्रः परमधार्मिकः। अलम्बुषायामुत्पन्नो विशाल इति विश्रुतः, तेन चासीदिह स्थाने विशालेति पुरीकृता। विशालस्य सुतो राम हेमचन्द्रो महाबलः, सुचन्द्र इति विख्यातो हेमचन्द्रादनन्तरः। सुचन्द्रतनयो राम धूम्राश्व इति विश्रुतः, धूम्राश्वतनयश्चापि सृञ्जयः समपद्यत। सृञ्जयस्य सुतः श्रीमान् सहदेवः प्रतापवान्, कुशाश्वः सहदेवस्य पुत्रः परमधार्मिकः। कुशाश्वस्य महातेजाः सोमदत्तः प्रतापवान्, सोमदत्तस्य पुत्रस्तु काकुत्स्थ इति विश्रुतः। तस्य पुत्रो महातेजाः सम्प्रत्येष पुरीमिमाम्, आवसत् परम प्रख्यः सुमतिर्नाम दुर्जयः। इक्ष्वाकोस्तु प्रसादेन सर्वे वैशालिका नृपाः, दीर्घायुषो महात्मानो वीर्यवन्तः सुधार्मिकाः। इहाद्य रजनीमेकां सुखं स्वप्स्यामहे वयम्,
श्वः प्रभाते नरश्रेष्ठ जनकं द्रष्टुमर्हसि सुमतिस्तु महातेजा विश्वामित्रमुपागतं श्रुत्वा नरवरश्रेष्ठः प्रत्यागच्छन् महायशाः पूजां च परमां कृत्वा सोपाध्यायः स बान्धवः प्राञ्जलिः कुशलं पृष्ट्वा विश्वामित्रमथाब्रवीत् धन्योऽस्म्यनुगृहीतोऽस्मि यस्य मे विषयं मुने सम्प्राप्तो दर्शनं चैव नास्ति धन्यतरो मम। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 47 सर्गः।